गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीरामवित्रवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरि ओम् जातवेदसे सुनामसो ममराति यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्म फलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथ्वी बहुलान उर्वी भव तोकायतनयाय शय्योः विश्वानिनो दुर्गः जातवेदः सिन्धुर्ननाव दुरितादिवर्षीम् अग्ने अत्रिवर्मणसा गृह्णानो अस्माकं बोध्यविता तनूना पृतराजितगुं सहमानमुग्रमग्निगुं पुवेम परमात् सदस्तात् सणं पर्षदति दुर्गाणि विश्वा शावद्देवो अतिदुरितात्यग्निः प्रद्रोषिकमेढ्यो अध्वरेषु सणाच्छहोता नभ्यश्च सत्सि स्वाचा आम्ये तनुवं पिप्रयस्मभ्यञ्च सौभगमाय जस्म गोभिर्दुष्टमयुजो निषिक्तन्तवेदेन्द्र विष्णोरनुसञ्चरेम नागस्य भृष्टमपि संवसानो वैष्णवी लोकैवमालयन्ता कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः